मिखुंगिरिशंतास्ते प्रकस्तावे शिवांगिरित्रातां कुरु माहिगुं श्रीहि पुरुखं जगतां शिवेन पचसात्वा गिरिशाख्या पुदामसि यथा नः सत्त्वमिच्छगतक्ष्मकुं सुमना असतम् धियावो चदधिवक्ता प्रथमो देव्यो भिक्कका आयुश्च सर्पाञ्चं भयन् सर्पाश्च जातु धान्योदराचिः परासुवा असौजस्ताम्रो अरुणपुतवभ्रुः सुमङ्गलः जय चैन गुंरुद्रा अभितो दिक्षुत्रिताः सहस्रसो वैखाग्नेड ईमहे असौजो वसर्पतिनीलग्रीवोऽपि लोहितः उतैनं गोपा अदस्रन्नुदहर्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीदुखे अथोजे अस्य चत्वा नो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्तंभयोराग्निर्जाम्माजाश्चते हस्त इखवः पुराता भगवो पाप्च्यन्धनुः कप्रदिनो विशल्यो वान्नवा उतम् अनेशन्स्य जा इखव आभूरस्य निखङ्गदिः जाते हेतिर्मेजुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमक्ष्मया परिभुजा परिते धन्वनो हे तीर्स्मान् विरुक्तु विश्वतः अथोज इकुस्तवारे अस्मन्निधेहितम् अवत च धनुष्वग्गुं सहस्राक्षसते कुधे निशीर्जशल्यानां मुखा शिवो नः सुमना भवन् नमस्त आयुधाय नातताय तृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उचन्तमुतमान उचितं मानोपदीः पितरं मोतमातरं मानः प्रियास्तन्नवो रुद्रारीरिकः मानस्तोके तनये मान आयुकिमानो गोकुमानो अश्वे कुरीरिकः मानो वीरानुद्रभामिनोपधीर्यमन्तः सतमित्वा हवामहे नमो हिरण्यबाहवे सेनान्यदिशाङ्गपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सिक्पिञ्जराजविकीमते पतीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बहुशाय व्याधिन्नानां पतये नमो नमो भवस्य हेत्ये जगतां पतये नमो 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 रुद्राय तदाजिने क्षेत्राणां पतये नमो नमः सूताय हन्ते त्वनानां पतये नमो नमो रोहितास्तपतये वृक्षाणां पतये नमो नमो भुवन्तये पारिष्कृताय पदीनां पतये नमो नमो मन्त्रिणे पारिषक्षाणां पतये नमो नमः उच्चैर्घोखाय वृन्दयते पतीनां पतये नमो नमः कृतृष्णाय तया धावते सत्त्वानां पतये नमो नमः सहमानाय इत्यादिन अभ्यादिनीनां पतये नमो नमो निखङ्गिरे ककुभायस्तेनानां पतये नमो नमो निचेरवै परितरायारण्यानां पतये नमो नमो वङ्कते परिवङ्कते स्थायूनां पतये नमो नमो निखङ्गिरस्कराणां पतये नमो नमः श्रीकाजिभ्यो जिघाभ्यो विश्वतां पतये नमो नमो श्रीमद्भ्यो नित्यं च देवग्रन्थानां पतये नमः नमः श्रीक्षिणीगिरिचराय कुलुञ्जानां पतये नमो नमः इकुन्धन्वाभ्यश्च ओ नमो नमः आदन्नवानेभ्यः प्रतिदधानिभ्यश्च ओ नमो नमः आयुषिभ्योभ्यश्च ओ नमो नमो विसृजिभ्योभ्यश्च ओ नमो नमः स्वपतिभ्यो दाभ्यश्च ओ नमो नमः शयानेभ्य आसीनेभ्यश्च ओ नमो नमः स्थितिभ्यो धाभ्यश्च ओ नमो नमः सभाभ्यः सभापतिभ्यश्च ओ नमो नमो स्वेभ्यो स्वपतिभ्यश्च ओ नमो नमः आप्यादिनीभ्यो विद्यन्तिभ्यश्च ओ नमो नमः उग्राविस्त्रिपुङ्गतिभ्यश्च ओ नमो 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 गणेभ्यो गणपतिभ्यश्च ओ नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च ओ नमो नमो वृत्तेभ्यो वृत्सपतिभ्यश्च ओ नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च ओ नमो नमः सेनाभ्यः सेनानिभ्यश्च ओ नमो नमो रथिभ्यो अरथेभ्यश्च ओ नमो नमः क्षत्रभ्यः सङ्ग्रहीतभ्यश्च ओ नमो नमो महद्भ्यो अर्भकेभ्यश्च ओ नमः नमस्तक्षिभ्यो रथकारेभ्यश्च ओ नमो नमः कुलालेभ्यः कर्मारेभ्यश्च ओ नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च ओ नमो नमः स्वर्भ्यो वृकेभ्यश्च ओ नमो नमः सुभ्यः स्वपतिभ्यश्च ओ नमो नमो भवाच रुद्राच नमः शुद्वाच पशुपतये च नमो